ॐ श्री गुरुभ्यो नमः। हरिविवों समिध्युवसे विषन्नग्ने विश्वाग्नायः एवस्वते समिध्यसे स नो वसूर्या भव संगच्छत्वं संवदत्वं संभो मनांसि जानतां देवाभागं यथा पूर्वहे संध्यानाना उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्रयेषां समानमन्त्रमभिमन्त्रयेवाह समानेन ॐ हविषः जुहोमि समानीव आकुरुतिः समाना हृदयानि वः समानमस्तु ॐ मनो यथावः सुषहासति ॐ शान्ति शान्ति शान्तिः। ॐ श्री गुरुभ्यो नमः। हरिविवों।